नमामि सुरासुरसदंगे नगरे तिरम्ये विभूषितांगं विविधैश्च भोगैः सतभक्तिमूर्ते प्रजमे समेकं श्रीनागनाथं शरणं प्रपद्ये महाद्विपार्श्वे जतते रमन्तं सम्पूज्यमानं सततं मुनीन्द्रैः सुरासुरादित्यं महोरगाद्ये केदारमीशं शिवमेकमीले सह्याद्रिशीर्षे विमले वसन्तम् गोदावरीतीर पवित्र देशे यद्यासनापातकमासुनासं प्रयाति तन्त्रं गतमीशमीले सुताम्रपर्णी जलराशियोगे निवाध्यसेतुं विशिखैरशङ्ख्यैः श्रीरामचन्द्रे समर्पितं रामेश्वराख्यं नियतं नमामि यम्राकिनी साकिनी सा समाजे निषेव्यमाणं पिशितासनैश्च सदेव भीमादिव्रत प्रसिद्धं तं सौम्यं भक्तहितं नमामि सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हृतपापवृन्दम् वाराणसीनाथमनाथनाथं श्रीनेश्वनाथं शरणं प्रपद्ये लीलापुरे रम्यविशालकेऽस्मिन् समुल्लसन्तं च जगद्वरे